एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि। ध्यायेत् सिंहः तं विनायकममुं दिग्बाहुमाद्ययुगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भृगुयुगं तु महोदर। नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय। स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः। हृदयं गणनास्तु हेरम्बो जठरं महान्। धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल। गणक्रीडौ जानुसङ्घे पुरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धि पादो गुल्फो सदावतु। क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सधावतु। अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु। आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर। प्रतिचां विघ्नहर्ता व्याद्वा यव्यां गजकर्णकः। कौबेर्यां निधिपः पायादिशान्यामीशनन्दन। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत।
राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् तु सान् सखीन् सर्वायुधधर पौत्रान् मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयादृतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि सप्तवारं जपेदद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशय 21वारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि
ध्यायेत् सिंहः तं विनायकममुं दिग्बाहुमाद्ययुगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगुयुगं तु महोदर नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः हृदयं गणनास्तु हेरम्बो जठरं महान् धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल गणक्रीडौ जानुसङ्घे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर प्रतिचां विघ्नहर्ता व्याद्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्यामीशनन्दन दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान्तु सान् सखीन् सर्वायुधधर पौत्रान्
मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षपिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयादृतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि। सप्तवारं जपेदद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशय। एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि। ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ययुगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा।
विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगुयुगं तु महोदर नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः हृदयं गणनास्तु हेरम्बो जठरं महान् धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल गणः क्रीडौ जानुसङ्घे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर प्रतिचां विघ्नहर्ता व्याद्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्यामीशनन्दन दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् तु सान् सखीन् सर्वायुधधर पौत्रान् मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षपिशाचतः
त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवे यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि सप्तवारं जपेदद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशय 21वारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत राजदर्शनवेलायां पठेदेतत्त्रिवारतः सः राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ययुगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगुयुगं तु महोदर नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो
जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः हृदयं गणनास्तु हेरम्बो जठरं महान् धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल गणक्रीडौ जानुसंघे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राचां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर प्रतिचां विघ्नहर्ताव्याद्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्यामीशनन्दन दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान्तु सान् सखीन् सर्वायुधधर पौत्रान् मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयादृतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि
सप्तवारं जपेदद्दिनानामेकविंशतिम् तत्तत्फलवाप्नोति साधको नात्र संशय। एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला। अतोऽस्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धुर्महर्षि। ध्यायेत् सिंहः तं विनायकममुं दिग्बाहुमाद्ययुगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भृगुयुगं तु महोदर। नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय।
स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः हृदयं गणनास्तु हेरम्बो जठरं महान् धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल गणक्रीडौ जानुसङ्घे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर प्रतिचां विघ्नहर्ता व्याद्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्यामीशनन्दन दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान्तु सान् सखीन् सर्वायुधधर पौत्रान् मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयादृतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि सप्तवारं जपेदद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशय एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत राजदर्शनवेलायां
पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टा साधुदेवद्रुहखला। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि। ध्यायेत् सिंहः तं विनायकममुं दिग्बाहुमाद्ययुगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भृगुयुगं तु महोदर। नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय। स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः। हृदयं गणनास्तु हेरम्बो जठरं महान्। धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल।
गणक्रीडौ जानुसंघे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वर प्रतिचां विघ्नहर्ता व्याद्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्यामीशनन्दन दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान्तु सान् सखीन् सर्वायुधधर पौत्रान् मयूरेशोऽवतास्तदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवे यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयादृतं मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि सप्तवारं जपेदद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशय एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह
कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्ष न बाधस्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रियाणां षडशीतितमेऽध्याये गणेशकवचं सम्पूर्णम्। एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्या नानाविधा दुष्टा साधुदेवद्रुहखला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुर्महर्षि ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ययुगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगुयुगं तु महोदर नयने भालचन्द्रस्तु गजास्य त्वष्टपल्लवो जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जय स्कन्धो पातु गजस्कन्ध स्तनो विघ्नविनाशनः हृदयं गणनास्तु हेरम्बो जठरं महान् धराधर पातु पार्श्वो पृष्ठं विघ्नहर शुभं लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबल गणक्रीडो जानुसंघे पुरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणियाशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः
सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रस्तपातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदा।